एकपञ्चाशः सर्गः धूम्राक्षाभिषेचनम् तेषां सुतुमुलं शब्दं वानराणां तरस्विनां नर्दतां राक्षसैः सार्धं तदा शुष्वाव रावणः स्निग्धगम्भीरनिर्घोषं श्रुत्वा च निनदं भृशं सचिवानां ततस्तेषां मध्ये वचनमब्रवीत् यथासौ सम्प्रशिष्टानां वानराणां समुत्थितः बहूनां सुमहान्नादो मेघानामिव गर्जतां व्यक्तं सुमहती प्रीतिरेतेषां नात्र संशयः तथा हि विपुलैर्नादैश्चुक्षुभे वरुणालयः तौ तु बद्धौ शरैस्तीक्ष्णैर्भ्रातरौ रामलक्ष्मणौ आयञ्च सुमहान्नादः शङ्कां जनयतीव मे एतत्तु वचनं जोक्त्वा मन्त्रिणो राक्षसेश्वरः उवाच नैऋतांस्तत्र समीपपरिवर्तिनः न्यायतां तूर्णमेतेषां सर्वेषामनचारिणां शोककाले समुत्पन्ने हर्षकारणमुत्थितं तथोक्तास्तेन सम्भ्रान्ताः प्राकारमधिरुह्यते तदृशुः पालितां सेनां सुग्रीवेण महात्मना तौ च मुक्तौ सघोरेण शरबन्धेन राघवौ समुत्थितो महावेगौ निषेधुः प्रेक्ष्य राक्षसाः सन्तरस्तरथयाः सर्वे प्राकारादवरुह्यते विषण्णवदना घोरा राक्षसेन्द्रमुपस्थिताः तदप्रियं दीनमुखा रावणस्य निशाचराः कृत्स्नं निवेदयामासु यथा द्वाक्यकोविदाः यौ ताविन्द्रजिता युद्धे भ्रातरौ रामलक्ष्मणौ निबद्धौ शरबन्धेन निष्पङ्कभुजौ कृतौ विमुक्तौ शरबन्धेन तौ दृश्येतेरणाचिरे पाशानिव छित्त्वा गजेन्द्रसमविक्रमौ तच्छ्रुरत्वा वचनं तेषां राक्षसेन्द्रो महाबलः चिन्ता शोकसमाक्रान्तो विषण्णवदनोऽब्रवीत् घोरैर्दत्तवरैर्बद्धौ शरैराशिविषोपमै आमोखैः सूरसङ्काटैः प्रमथ्येन्द्रजितायुधि तदस्त्रबन्धमासाद्य यदि मुक्तौ रिपु मम संशयस्थमिदं सर्वमनुपश्याम्यहं बलं निष्फलाः खलु संवृत्ताः शरावासुकितेजसः आदत्तं येस्तु सङ्ग्रामे रिपूणां मम जीवितम् एवमुक्त्वा तु संक्रुद्धो निःश्वसन्न गुरो यथा अब्रवीद्रक्षसां मध्ये धूम्राक्षं नाम राक्षसं बलेन महता युक्तो राक्षसां भीमविक्रमा त्वं वधार्याभिनिर्याहि रामस्य सह वानरैः एवमुक्तस्तु धूम्राक्षो राक्षसेन्द्रेण धीमता कृत्वा प्रणामं संहृष्टो निर्जगामनृपालयात् अभिनिष्क्रम्य तद्वारं फलाध्यक्षमुवाचः त्वरयस्व बलं तूर्णं किञ्चिरेण ययुत्सतः धूम्राक्षवचनं श्रुत्वा बलाध्यक्षो बलानुगः बालमुद्योजयामास रावणस्याज्ञयादृतं ते बद्धकण्ठा बलिनो घोररूपा निशाचराः विगर्जमाना संवृट्टा धूम्राक्षं पर्यवारयन् विविधायुधहस्ताश्च शूलमुत्करपाणयः गदाभिः पट्टसैर्दण्डैरासैर्मुसलैर्भृशं परिगैर्भिण्डिपालैश्च भल्लैः प्रासैः परश्वथैः निर्ययुरक्षसादिग्धो नर्दन्तो जलदा यथा रथैः कवचिनत्वन्ये ध्वजैश्च समलङ्कृतैः सुवर्णजालविहितैः खरैश्च विविधाननैः हयैः परमशीघ्रैश्च गजेन्द्रैश्च मदोत्कटैः निर्ययुराक्षसव्याघ्रा व्याघ्रा इव दुरासदाः वृकसिंहमुखैर्युक्तं खरैः कनकभूषणैः आरुरोह रथं दिव्यं धूम्राक्षः खरनिस्वनः स निर्यातो महावीर्यो धूम्राक्षो राक्षसैर्वृतः प्रहसन् पश्चिमद्वारं हनुमान् यत्र यूथपः रथप्रवरमास्थाय खरयुक्तं खरस्वनं प्रयान्तन्तु महाघोरं राक्षसं भीमविक्रमम् अन्तरिक्षगताघोराः शकुना प्रत्यवारयन् रथशीर्षे महान् भीमो गृद्धश्च निपपातः ध्वजाग्रे ग्रथिताश्चैव निपेतुः कुणपाशनाः रुधिरार्ध्रो महान् श्वेतः कबन्धः पतितो भुवि विस्वरं ज्योत्सृजन्नादं धूम्राक्षस्य समीपतः ववर्षरुधिरं देवः सञ्चचाल च मेदिनी प्रतिलोमं ववो वायुः निर्घात समनिस्वनः तिमिरौघावृतास्तत्र दिशश्च च शकाशिरे स तूत्पातांस्तदा दृष्ट्वा राक्षसानां भयावहात् प्रादुर्भूतान् सुघोरांश्च धूम्राक्षो व्यथितो भवत मुमुहुः रक्षसा सर्वे धूम्राक्षस्य पुरस्सरा ततः सुभीमो बहुभिर्निशाचरैर्वृतोऽभिनिष्क्रम्य रणोत्सुको बलि ददर्शतां राघवबाहुपालितां महोगकल्पां बहुवानरीं च मोमित्यार्षे श्रीमद्रामायणे वाल्मीकियादिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां युद्धकाण्डे धूम्राक्षाभिषेचनं नाम एकपञ्चाशः सर्गः। जानकीकान्तस्मरणं जय जय राम राम।